अस्मद्गुरुभ्यो नमः। अस्मत्सर्वगुरुभ्यो नमः। नहीं, अस्मद्गुरुभ्यो नमः। अस्मत्परमगुरुभ्यो नमः। अस्मत्सर्वगुरुभ्यो नमः। श्रीमते रामानुजाय नमः। श्री गुरु परंपरायै नमः। अस्मद्गुरु परंपरायै नमो नमः। वेदांत दर्शन परिचय। दर्शन ग्रंथे एकादश वर्गीय दर्शन ग्रंथे प्रथम दर्शन ग्रंथे दशमः पाठः वेदांत परिचयः वेदांत दर्शनम्। तत्र प्रस्तावना पठतु। सनातन धर्मानुयायिनां श्रद्धालूनाम् अस्माकं ज्ञानप्राप्तिः एव चरमं लक्ष्यं। न केवलम् अस्माकम् एव अपितु पाश्चात्यविद्वांसः अपि आजीवनं जीवनस्य सारम् एव शोधयन्ति। यतोहि ज्ञानेन एव सुखं प्राप्यते। धनेन पदार्थेन वा यत् सुखम् अनुभूयते तत्तु केवलं सामयिकम्। लोके हि सर्वेपि मनुष्याः प्रायः सुखमेव मे स्यात् न दुःखं मनागपि इति चिन्तयन्ति। तथापि सुखप्राप्तये किमपि न कुर्वन्ति। शाश्वतसुखस्य मार्गदर्शकाः सन्ति वेदाः। वेदान्तादिषु निहितं ज्ञानं सम्प्राप्यैव शाश्वतं सुखं प्राप्यते। एतादृशानां सुखप्रदायक वेदान्तादि शास्त्राणां किञ्चित् परिचयं पाठे अस्मिन् प्राप्नुयामः। वेदांत परिचयः तत्कृते प्रस्तावनां यच्छति। सनातन धर्मानुयायिनां श्रद्धालूनाम् अस्माकं वयं धर्मानुयायिनः धर्ममनुसृत्य गच्छामः। तदपि सनातनं धर्मं। सनातनं नाम शाश्वतम् इत्यर्थः। यस्य कदापि नाशः एव नास्ति सः सनातनः नित्यः इत्यर्थः। नित्यधर्मानुयायिनः शाश्वतधर्मानुयायिनः। हिन्दूधर्मः भारतीयधर्मः सनातनधर्मः शाश्वतधर्मः। तत्र अनेके मताः वर्तन्ते, अनेकाः सम्प्रदायाः वर्तन्ते, परन्तु धर्मः एक एव। स च धर्मः सनातनधर्मः हिन्दूधर्मः भारतीयधर्मः। सनातनः सः धर्मः भारतीयधर्मः। भा नाम ज्ञानं, ज्ञाने रतः धर्मः। विद्याधर्मः सद्विद्याधर्मः ज्ञानप्रधानः धर्मः अयम्। तादृश ज्ञानप्रधान शाश्वत धर्मानुयायिनाम् अस्माकं शाश्वत धर्म अनुसरणे अस्मत् सविधे किं वर्तते इति चेत् श्रद्धा। श्रद्धया एव वयं तस्य अनुसरणं कुर्मः। तत्र किमपि वैज्ञानिकीं चिन्तनं वा वैज्ञानिकं किमपि चिन्तनं वा कार्यकारणभावं वा कमपि वयं तत्र न पश्यामः। कमपि लाभादिकमपि भौतिकं किमपि वयं नालोकयामः। केवलं श्रद्धया तस्य धर्मस्य धर्मोऽपि कः धार्यते इति धर्मः यः सर्वैः अपि सनातनैः शाश्वतैः ज्ञानानुयायिभिः ध्रियते। सर्वैः अपि ध्रियते, अतः धर्मः।
धारणात् धर्मः इत्युच्यते। तस्य धारणं वयं कुर्मः श्रद्धया, तस्य अवलम्बनं कुर्मः वयं श्रद्धया। कस्य? सनातनस्य शाश्वतस्य धर्मस्य। अतः सनातनधर्मत्वादेव हेतोः, ज्ञानप्रधानत्वादेव हेतोः तादृशस्य धर्मस्य अनुसरणस्य किं फलमिति चेत् ज्ञानप्राप्तिः एव फलम्। अतएव उक्तं ज्ञानप्राप्तिरेव चरमं लक्ष्यम् अस्माकम्। अस्माकं चरमं लक्ष्यं किमिति चेत् ज्ञानप्राप्ति। अतः ज्ञानप्रधानत्वात् श्रद्धया तस्य अनुसरणं कुर्वन्तः वयं ज्ञानमेव अर्जयामः। न केवलम् अस्माकं पाश्चात्याः अपि ज्ञानप्रधानाः भूत्वा ज्ञानस्य अर्जने प्रवृत्ताः सन्तः पूर्णं स्वीयं जीवनम् अर्पयन्ति। अतः न केवलम् अस्माकमेव अपि तु पाश्चात्यविद्वांसः अपि आजीवनं जीवनस्य सारं शोधयन्ति। जीवनस्य सारं किमिति चेत् ज्ञानम्। जीवनस्य सारभूतस्य ज्ञानस्य प्राप्तिः कस्मात् भवति इति चेत् सनातनधर्मात् भवति। धर्मात् भवति, सनातनधर्मात् भवति, शाश्वतधर्मात् भवति। श्रद्धया शाश्वतस्य धर्मस्य अनुसरणात् तद्भवति। अतएव धर्मानुसरणे कोऽपि इतः ततः प्रश्नो न भवति। तत्र केवलं श्रद्धा करोतु इति चेत् क्रियते। कुतः चेत् श्रद्धा एव तत्र मूलम्, अन्यत् किमपि नास्ति। विचारः न, मन्थनं नास्ति। तत् मन्थनं नास्ति, विचारो नास्ति, तथापि तस्य अनुसरणात् ज्ञानस्यैव प्राप्तिः। इसलिए इस धर्म को आप अनुसरण करते रहो, आचरण करते रहो, आपको कुछ प्राप्त हो जाएगा, ऐसा बोलते। और निश्चयेन वदन्ति एतस्मात् धर्मात् भवत्कृते एतादृशं फलं प्राप्यत एव इत्यपि निश्चयेनापि उच्यते ऋषिभिः, क्रान्तदर्शिभिः, धर्मानुसारिभिः, निष्ठापठिष्ठैः। ये धर्मस्य निष्ठया अनुसरणं कृत्वा पठिष्ठाः भवन्ति तैः उच्यते। अतः तेषां वचनं शासनं भवति अस्मत्कृते। अतः तस्य वचनस्य अनुसरणं वयं चक्षुर्निमील्य अपि कुर्मः। पाश्चात्याः अपि सर्वेपि विद्वांसः जीवनस्य सारं शोधयन्ति। तत्सारं ज्ञानं तत् सनातनधर्मे एव वर्तते। अतः ज्ञानेनैव सुखं प्राप्यते। आप कितने भी करो, कितने भी वो करो, परंतु जितना जानते हैं उतना उसमें आनंद मिलेगा। सुखम कस्मात् भवति? ज्ञानेनैव, न धनेन नापि भौतिकेन पदार्थेन। गृह आहार भोजन व्यवस्था यदि कार्यानादिकं वा अन्यद्वा किमपि वा सर्वं साधनसम्पदेव। तेन केनापि सुखम् उत्तमं शाश्वतं न लभ्यते, ज्ञानेनैव लभ्यते। विद्यया एव लभ्यते, सद्विद्यया एव लभ्यते, ब्रह्मज्ञानेनैव लभ्यते। यावत् ज्ञानम् अधिकात् अधिकतरम् अग्रे गच्छति तावत् सुखम् इत्याकारकं शाश्वतं नित्यं योग्यं चरमं प्राप्यते। अतः वदते
ज्ञानेनैव सुखं प्राप्यते धनेन पदार्थेन वा यत् सुखम् अनुभूयते तत् केवलं सामयिकं सुखं समये प्राप्यमानं सुखम् यानादिना सुखम् इतः तत् प्राप्तिपर्यन्तमेव न तु शाश्वत धनेन सुखम् अस्माकं शरीरादीनां साधनसम्पत्त्या परिरक्षणादावेव गृहेण सुखं केवलम् आतपादिना वर्षादिना तु अस्माकं शरीररक्षणपर्यन्तमेव सुखनिद्रा प्राप्त्यर्थमेव गृहादिकं व्यवस्थादिकं सर्वमपि समये एव भवति परन्तु शाश्वतं सुखं तु ज्ञानेनैव प्राप्यते अतः सनातनधर्मस्य मुख्यं लक्ष्यं ज्ञानप्राप्तिः तज्ज्ञानं यादृशं योग्यं पुष्टं भवति तावत् तेन ज्ञानेन प्राप्यमानं फलं सुखातिशयं भवति लोके हि सर्वेऽपि मनुष्याः प्रायः सुखमेव मे स्यात् न दुःखं मनागपि इति चिन्तयन्ति लोकेऽपि एवमेव सुखम में स्यात् दुखम न मनागपि क्षणमपि मत्कृते दुखम मास्तु इसलिए तो इतना सुख संपत्ति का पूरा व्यवस्था करने में जुड़ जाते हैं परंतु तत्सर्वं केवलं शरीर सुख पर्यन्तमेव वर्तते परंतु आत्मसुखम् इत्येतावत् पर्यन्तं गच्छामः चेत् तत् ज्ञानेनैव प्राप्यमानं भवति यतः दर्शयन्ति लोकेऽपि मनुष्याः प्रायः सुखमेव मे भवतु दुःखं मे मनागपि मा भवतु इत्येव चिन्तयन्ति कुन्ती मातरं विहाय सा एका एव एवं रूपेण चिन्तयति कृष्णं प्रार्थयते मुझे इतना दुख दो कि मैं आपको ना भूल जिस दुख के कारण से मैं आपको नहीं भूल जाऊं दुःखमेव यत् अतः लोके तु वयं सर्वेपि दुःखं मा भवतु सुखमेव भवतु इति चिन्तयामः तथापि सुखप्राप्तये तु वयं लोके जनाः मनुष्याः न किमपि कुर्मः सुखप्राप्तये किमपि न कुर्वन्ति तथापि सुखं तत्रापि शाश्वतं सुखं तत्तादृशस्य सुखस्य कृते अस्माकं कृते मार्गदर्शकरूपेण विद्यमानाः वेदाः वेदः नाम किं ज्ञानमेव वेदः ज्ञानराशिः इत्येव खलु उच्यते वेदाः एव शाश्वतस्य सुखस्य अस्माकं कृते मार्गदर्शकाः अतः वेद वेदान्तादिषु निहितं ज्ञानं सम्प्राप्यैव शाश्वतं सुखं प्राप्यते वेदे वेदान्ते वेद वेदान्त उपबृंहित पुराणादिकं वेद वेदान्त उपबृंहित पुराण इतिहासादिकं रामायण महाभारत भारतादिकम् इत्यादिकम् अवलम्ब्यैव वयं ज्ञानं प्राप्नुमः तस्मात् सुखं प्राप्नुमः तत्र निहितं तत्र निशेषेण हितार्थमेव रक्षितं ज्ञानं कुत्र वेदे वेदान्ते वेद वेदान्त उपबृंहित पुराणादिषु सर्वत्रापि निहितं ज्ञानमेव तत् ज्ञानं सम्प्राप्य एव अस्माभिः शाश्वतं सुखं प्राप्यते एतादृश सुखप्रदायक वेदः वेदान्तः शास्त्रादिकं पुराणादिकं तत्र वेद वेदान्तादीनां विशेषतः वेदान्तस्य किञ्चिदिव परिचयं वयम् अस्मात् पाठात् प्राप्नुमः अतः अयं पाठः आरभ्यते वेदान्तपरिचय इति वेदान्तः इत्युक्तं चेत् वेदस्य अन्तः अतः को नाम वेदः इति वेदोऽपि ज्ञातव्यः
वेदस्य अन्तभागः वेदान्तः नाम उपनिषत्। अतः वेदः कः? वेदः ज्ञानराशिः। मातृभूमेः मृत्तिका शिरसा वन्द्या यतो हि अस्यां भूमौ संस्काररूपं बीजं बपितवन्तः अस्मात् पूर्वजाः ऋषयश्च। अस्मत्पूर्वजाः ऋषयश्च अत्र बीजस्य आवापं कृतवन्तः, वपितवन्तः। बीजस्य आवापः, बीजप्रसारं कृतवन्तः। कीदृशस्य? संस्काररूपस्य बीजस्य। अतः मातृभूमिः एव अस्माभिः वन्द्यते। यतोहि संस्कारः एतस्याः भूमेः परस्तात् अस्माभिः प्राप्यते। ऋषिभिः पूर्वजैः सर्वैः अपि, अस्माकं पूर्वजैः तैः सर्वैः अपि एषः संस्कारक्रमः कश्चन अभिवर्धितः, प्रसारितः, समुद्भावितः, योग्यरूपेण अस्मत्कृते उपदिष्टः, योग्यरूपेण परम्परायामपि आनीतः। भाग्यवन्तो वयं यद् भारतभूमौ जन्म लब्धवन्तः। पाश्चात्यास्तु अत्र आगत्य एतादृशं संस्कारादिकम् आलोक्य वन्दनं कुर्वन्तः। ईदृशं संस्कारम् अस्मात् कृते भवेत् इत्येवं रूपेण जिज्ञासया अत्र अटन्ति। वयं तु अत्रैव जन्म लब्धवन्तः इति कृत्वा वयं तु भाग्यशालिनः। अस्माकं रक्तस्य कणे कणे अपि पूर्वजानां ऋषिप्रवराणां सर्वेषां च संस्कारादिकं वर्तते। केवलम् अस्माभिः सः संस्कारः जागरणीयः। अतः वदति वयं भारतभूमौ जन्म लब्धवन्तः, अतः वयं भाग्यवन्तः। ज्ञानपरम्परायाः, संस्कारपरम्परायाः, जीवनमूल्यानां च वाहकाः वयं। वयं जन्म प्राप्तवन्तः, अतः संस्कारवाहकाः वयं, मूल्यस्य वाहकाः वयं, मानवमूल्यस्य वाहकाः वयं। संस्कारपरम्परायाः अपि वहनम् अस्माभिरेव कर्तव्यम्। ज्ञानपरम्परा कथम् आगच्छति चेत् परम्परया आगच्छति। अस्माकं जन्म इत्यादिना एव आरब्धं। जन्मैव अस्माकम् अत्र अभूत्। अतः रक्तस्य कणे कणेपि अस्मासु संस्कारादयः निहिताः। अतः अस्माभिरेव एतस्य वहनं कर्तव्यम्। अतः भारतभूमौ ये जन्म लभन्ते तेषाम् इदं दायित्वं। कदाचित् विश्वशान्तिः न भवति तर्हि भारतीयाः एव कारणीभूताः। यतोहि येभिः संस्कारस्य वहनं सम्यक् न कृतम्, येभिः अस्माभिः संस्कारस्य परिरक्षणं सम्यक् न कृतम्, येभिः अस्माभिः सनातनधर्मपरम्परायाः वहनं शास्त्रोक्तरीत्या वेदान्तादिषुक्तरीत्या सम्प्रदायबद्धरीत्या ऋषिपरम्परायामुक्तरीत्या अस्माकम् आचार्यपरम्परायामुक्तरीत्या वहनं न कृतम्। अतः वयमेव तत्र कारणीभूताः भवामः। अतः स्पष्टयन्ति जीवनमूल्यानां च वयं वाहकाः। ज्ञानस्य, संस्कारस्य, जीवनमूल्यस्य च बीजमस्ति वेदः। एतत् संस्कारादिकम् अस्मत्कृते कस्मात् लब्धम्? एतत् ज्ञानं यत् इदानीम् अस्माकं सविधे वर्तते तत् कस्मात् लब्धम्? सर्वं वेदसाहित्यात् लब्धम्। कोऽयं वेदः? वेदः ज्ञानराशिः, साक्षात् वेदनारायणः। वेदरूपेण सः भगवानेव नारायणः, ईश्वरः एव, परमपुरुषः एव तत्र वर्तते। अतः वेदः अन्यः कोऽपि नास्ति। वेदः परमपुरुषस्य एकः ज्ञानरूपः आकारः।
सः ज्ञानराशिरूपेण भगवान् एव वर्तते। अतः भगवान् वेदः इत्युच्यते। वेदनारायणः इत्युच्यते। वेदब्रह्मा इत्येवं रूपेण उच्यते। सनातनधर्मस्य च आधारः वेद एव। वेदशब्दमेव पश्यन्तु। वेदः नाम ज्ञानं। कुतः विधिज्ञाने इति धातुना समुत्पन्नः अयं वेदशब्दः। विधिज्ञाने इत्यस्मात् धातोः निष्पन्नोऽयं वेदशब्दः। ज्ञानपर्यायः वेदः ज्ञानं। वेदः इस् ईक्वल् टु ज्ञानम्। अतः ज्ञानप्राप्त्यर्थमेव वयम् उत्सुकाः। ज्ञानेनैव परमं सुखं लभ्यते। तर्हि ज्ञानराशिरूपेण ज्ञानरूपेणैव ज्ञानस्य एकं फिजिकल भौतिकं स्वरूपं फिजिकल अपीयरेन्स् इति चेत् वेदः। अतः वेदः शब्दः एव विधिज्ञाने इति धातोः समुत्पन्नः। अतः ज्ञानपर्यायः वेदः। अतः उक्तं वेदः इस् ईक्वल् टु ज्ञानं। वेदः अर्थात् ज्ञानालयः। वेदपठनं भवति चेत् ज्ञानस्यैव धारायाः पठनं भवति। प्रत्येकोऽपि वेदपाठी एकैकज्ञानस्य आलयः सः। यतोहि तस्मिन् वेदे ज्ञाने सनातनं ज्ञानं निहितं, शाश्वतं ज्ञानं निहितं। यस्मात् शाश्वतं नित्यं सुखं लभ्यते तत्तादृशस्य ज्ञानस्य निशेषेण स्थितिः तस्मिन् वेदे वर्तते। अतः यत्र च सनातनज्ञानं निहितं सः ज्ञानालयः। एतादृशस्य वेदस्य उत्पत्तिविषयेपि अस्माभिः एषः वेदः कस्मात् आगतः, केन प्रणीतम्? यतोहि साहित्यम्। इदानीम् एकं काव्यं चेत् अहं लिखामि, सः अन्यथा सः लिखति। एकस्य ग्रन्थस्य ग्रन्थकारः भवति। अतः अस्य उत्पत्तिः वेदस्य कस्मात् अभवत् तत्तु अस्माभिः ज्ञातव्यम्। वेदः कति अस्ति तदपि अस्माभिः ज्ञातव्यम्। वेद एव वदति अनंता वै वेदाः। वेद कितना है ऐसा समझने के लिए प्रयास नहीं करो, क्योंकि वेद अनंत है, क्योंकि ज्ञान अनंत है। ज्ञानस्य कुत्रापि अन्तं वर्तते वा, सीमा अस्ति वा, नास्ति। अतः अनंता वै वेदाः इत्युक्तरीत्या वेदस्य अनन्त्यम् अनादित्वं च सिद्ध्यति। अनन्तः वेदः न अन्तः तस्य, अन्तः तस्यैव न भवति यस्य आदिर्नास्ति। अतः वेदस्य कृते आदिरपि नास्ति अन्तोऽपि नास्ति। अतः वेदः ज्ञानं तत् शाश्वतम्। अतः ज्ञानप्रधानः अयं धर्मः, सनातनधर्मः अपि शाश्वतम्। अत एव ज्ञानप्रधानः अयं धर्मः सनातनधर्मः इत्येवं रूपेण उच्यते। अत एव वेदाः अनन्तः, आदिर्नास्ति, नित्यः। अतः अयं वेदः कस्माच्चिदपि उत्पन्नः नास्ति। अयं नित्यः, पुरुषेण निर्मितो नास्ति। एतत् काव्यम् अनेन पुरुषेण निर्मितं, तत् शास्त्रम् अनेन ऋषिणा प्रणीतम्। एषः वेदः अनेन प्रणीतः इति नास्ति, पुरुषेण निर्मितो नास्ति। पुरुषे पौरुषेयः न, पुरुषादागतः न, अतः अपौरुषेयः वेदः। अत एव वेदाः अपौरुषेयाः इत्येव वैदिकाः भणन्ति। वेदः अपौरुषेयः, पुरुषनिर्मितो नास्ति, तत्र दोष एव नास्ति। पुरुषनिर्मिते एव खलु दोषः। मया एतद् गृहं निर्मितम्, अतः अत्र अनेके दोषाः भवन्ति।
मया एतद् यानं निर्मितं कार्यानम् अतः तत्र अनेके दोषाः भवन्ति मया एतद् कंप्यूटर यन्त्रं निर्मितम् अतः अत्र दोषाः भवति मया एकः पुत्रः निर्मितः समुत्पादितः पुत्री निर्मिता समुत्पादिता अतः तत्र दोषः भवितुमर्हति परन्तु एषः वेदः केनापि न निर्मितः न उत्पन्नः नित्यरूपेण ज्ञानं कस्मात् उत्पद्यते ज्ञानं तु नित्यं शाश्वतम् अतः ज्ञानराशिः वेदराशिः नित्यः अपौरुषेयः तस्य कोऽपि कर्ता नास्ति अतएव वैदिकाः वेदः अपौरुषेयः अपौरुषेयः इत्येवं रूपेण भणन्ति वारं वारं कथयन्ति अपौरुषेयाणां एतेषाम् उत्पत्तिः कस्मादभूत् एषः प्रश्नः एव योग्यो नास्ति अपौरुषेयः इति उच्यते कस्मादभूत् इति कथम् उच्यते वक्तुमेव न शक्यते तथापि श्रुतिः वेदः एव तत्कृते समाधानं यच्छति वेदः अपौरुषेयः नित्यः वेदः परंतु कस्माद् आगतः इतना ग्रंथ राशि में हमारे सामने पड़ा है ना एतावान् ऋग्वेदः एतावान् सामवेदः एतावान् अथर्ववेदः इति वेदस्य विभागमपि कृत्वा पुरतः दर्शयन्ति वेदसाहित्यं चत्वारो वै वेदाः एकैके कस्मिन्नपि वेदे अनेकाः शाखाः वर्तन्ते माध्यन्दिनी शाखा तैत्तिरीय शाखा कृष्णयजुर्वेदः शुक्लयजुर्वेदः काण्वशाखा आश्वलायन शाखा भिन्न भिन्न रूपेण शाखादिकमपि वयं वदामः पैप्पलादशाखा इत्यस्ति खलु एतेषां वेदानाम् अपौरुषेयाणां वेदानाम् उत्पत्तिः कस्मादभूत् इत्यस्याः जिज्ञासायाः समाधानं साक्षात् बृहदारण्यकोपनिषत् वेदस्य अन्तभागः वेदान्तरूपेण विद्यमानः उपनिषदेव वेदः एव ब्रवीत् किमिति अस्य महतो भूतस्य निश्वस्य मेतदृग्वेदो यजुर्वेदः सामवेदोऽथर्वाङ्गिरसः स्वयं श्रुतिरेव स्वस्य उत्पत्ति विषये वदति किमिति ये अस्य महतो भूतस्य महापुरुषस्य महत् ब्रह्म बृहत् इत्येवं रूपेण विद्यमानस्य ब्रह्मतत्त्वस्य पुरुषोत्तमस्य मुखात् निश्वासः भवति उच्छ्वासः निश्वासः निश्वासरूपेण एषः वेदः महापुरुषस्य तस्य पुरुषोत्तमस्य ईश्वरस्य परमात्मनः निश्वासरूपेण वेदः आगतः निश्वसितमेतदृग्वेदः यजुर्वेदः सामवेदः अथर्ववेदः चतुर्णां वेदानाम् उत्पत्तिः परब्रह्म पुरुषोत्तमस्य निश्वासेन उच्छ्वासः निश्वासः निश्वासेन समभूत् समभवत् एतादृशः वेदः पूर्वम् एक एव आसीत् निश्वासरूपेण एषः वेदः आगतः एषः वेदः पूर्वं परमपुरुषमुखारविन्दात् आगतोऽयं वेदः नित्यो वेदः सः परमपुरुषः तस्य उपदेशमकरोत् नित्यरूपेण विद्यमानस्य तस्य वेदस्य स्वकीय निश्वासरूपेण परमपुरुषः ईश्वरः तस्य उपदेशं करोति विद्यमानस्यैव उपदेशं करोति नित्यो वेद तस्य चतुर्मुखाय उपदेशं करोति चतुर्मुखाः मनवे करोति एवं परंपरया सर्वेषां कृते समागच्छति एतादृशः वेदः एक एव आसीत् एकोऽयं वेदः स्वयं सः परमपुरुषः
वेदव्यासरूपेण अवतारं प्राप्य तस्य विभागं कृत्वा, यतोहि धारणं कर्तव्यं वेदस्य, मनुष्येष्वपि धारणसामर्थ्यम् अल्पं भवति, मन्दं मन्दं क्षीणं भवति। पूर्वं चतुर्णामपि वेदानाम् अध्ययनम् एक एव विद्वान् ज्ञानी पुरुषः करोति स्म। इदानीं तावतां करणं न शक्यम्। अतएव पूर्वं चतुर्वेदी इत्यासीत्, अतएव पूर्वं त्रिवेदी इत्यासीत्, ततोप्यनन्तरं द्विवेदी इत्यागतः। इदानीं तु एकवेदी, एकवेदी अपि नास्ति, उपयुक्तवेदी। किंचित भागमेव अध्ययनं करोतु। जितना मेरे लिए पूजा के लिए चाहिए उतना ही मैं अध्ययन करूंगा। अतः मनुष्याणां क्रमेण ज्ञानस्य धारणे अपि क्षीणता भवति। पूर्वजाः चतुश्शास्त्रिणः आसन्, शास्त्रचतुष्टयमपि पठन्ति स्म। इदानीम् एवं कर्तुं शक्यते वा? शास्त्रमेकं पठामः चेत् तदेव अधिकं, तदपि पूर्णरूपेण पठामो वा न वा? यावत् पाठ्यग्रन्थरूपेण ग्रन्थे स्थापितं तावदेव वयम् अध्ययनं कुर्मः। अतः अस्माकं ज्ञानस्य क्षीणताम् आलोक्य भगवानेव वेदव्यासरूपेण अवतारं प्राप्य तस्य विभागं कृत्वा चतुर्धा विभागं कृत्वा अस्मत्कृते आयच्छति। परन्तु भगवता वेदव्यासेन विषयदृष्ट्या चत्वारः विभागाः कृताः। तमेव विभागं वयं ऋग्वेदः, यजुर्वेदः, सामवेदः, अथर्ववेदः इति जानीमः। किमर्थं भगवता वेदव्यासेन चत्वारः विभागाः कृताः? तस्य प्रमाणं श्रीमद्भागवते ततः सप्तदशे जातः सत्यवत्यां पराशरात् चक्रे वेदतरोश्शाखां दृष्ट्वा पुंसोऽल्पमेधसः। पुंसः पुरुषाणां पुरुषस्य अल्पमेधसं दृष्ट्वा, मेधाशक्तिः अल्पाभूत क्षीणाभूत, ये धारण नहीं कर पाता है, इसलिए उसको छोटा कर दिया। अभी भी स्कूलों में यही करते हैं ना, छात्राणाम अल्पमेधसं दृष्ट्वा, आप इसको छोटा करो, कम करो, जितना चाहिए उतना ही दो, अभ्यास करवा दो, जिज्ञासा के रूप में, प्रश्नोत्तर के रूप में थोड़ा थोड़ा दे दो। पुंसाम अल्पमेधसं दृष्ट्वा इदानीं यदि विद्याधिकारिणः ये वर्तन्ते, एजुकेशन डिपार्टमेंट, ते तस्य एवं रूपेण विभागम् अस्माकं परस्तात्, विदुषां परस्तात् कारयित्वा छात्रेभ्यः यच्छति। तथा भगवान् वेदव्यासः एव स्वयं दृष्ट्वा विभागं कृत्वा, विषय आधारेण विभागं कृत्वा, भवन्तः एतत् शाखां पठन्तु, अन्ये एतत् शाखां पठन्तु, ते इमां शाखां पठेयुः इत्येवं रूपेण विभज्य अयच्छत्। वेदतरोः शाखां, वेदसरोः शाखां चक्रे, वेदतरुः आसीत् वृक्षः, तस्य शाखारूपेण विभागं करोति। किं दृष्ट्वा? पुंसः अल्पमेधसः दृष्टः। कलौ अल्पमेधसः जनान् सन्मार्गे नेतुं वेदस्य विभागः। यतोहि यदि सम्पूर्णो वेदोऽध्येयः इति वदामः, तेषाम् अध्ययनमेव पूर्णं न भवति, संस्कारादिभिः भरिताः न भवन्ति, तस्य प्रचारं न कुर्वन्ति, वेदधर्मप्रचारं न कुर्वन्ति, तदानीं वेदधर्मसंस्कारः समाजे न भवति। समाजे न भवति चेत् समाजः तदानीम् असंस्कृतः भवति, यथा इदानीं दृश्यते। तत्र कारणं वयमेव वेदस्य अध्ययनं न कुर्मः, अधीतस्य वेदस्य तस्य समाजे विनियोगः
न कुर्मः वयम् अतः एव एवं रूपेण संस्कार अभावः लोके दृश्यते। इसलिए तत्र ब्राह्मणाः एव वेदाधिकारिणः एव कारणभूतः। कलौ अल्पमेधसः जनान् सन्मार्गे नेतुं वेदस्य विभजनमकरोत्। चत्वारोऽपि वेदाः स्वीयं मौलिकं स्थानं भजन्ते। चत्वारोऽपि वेदाः विषय विभागेन तस्य तस्य एकैकं स्थानं वर्तते। ऋग्वेदः ऋग्भिः ऋचा ऋग्भिः भरितः, स्तोत्रैः भरितः, स्तवनपरकः। यजुर्वेदः यजतीति यजुः यजनपरकः यागपरकः भवति यजुर्वेदः। सामवेदः साम नाम गानं गानपरकः भवति अतः सामवेदः। अथर्ववेदः अथर्वं नाम अथर्वो नाम विज्ञानं विज्ञानपरको वेदः अथर्ववेदः। स्तुतिः यजनं गानं विज्ञानम् इति विषयभेदेन वेदे भेदः कृतः, विभागः कृतः, विभज्य अस्मत्कृते प्रकाशितः पराशरैः तैः अनुग्रहः कृतः। पराशरैः तैः अनुग्रहः कृतः। चतुर्णामपि वेदानाम् उपदेशोऽपि भगवता व्यासेन स्वयोग्येभ्यः शिष्येभ्यः। परम्परा तु प्रारम्भणीया खलु। विभागः कृतः। विभक्तस्यापि वेदस्य स्वयं वेदव्यासः उपदेशं कृत्वा तस्य वेदस्य प्रचारार्थं विनियोगमपि करोति। भवान् एतस्य वेदस्य प्रचारं करोतु, भवान् एतस्य वेदस्य प्रचारं करोतु। तत्र तत्रर्ग्वेदधरोपैलः सामगो जैमिनिष्कविः वैशम्पायन एवैको निष्णातो यजुषामुत। अथर्वाङ्गिरसामासीत् सुमन्तुर्दारुणो मुनिः। तत्र ऋग्वेदधरः तत्र ऋग्वेदधरः तत्र ऋग् इत्येवं रूपेण सन्धिर्भवति। ऋग्वेदधरः कः? पैलः। पैल ऋषये ऋग्वेदस्य उपदेशमकरोत्। जैमिनये साम